त्रैलोक्यलक्ष्मीमदभृत्सुरेश्वरो यदा घनैरन्धकरैर्ववर्षः तदा करोद्य स्वफलेन रक्षणं तं गोपबालं गिरिधारिणं भजे। यः पाययन्तीमधिरुह्य भूतनां स्तन्यं भवौ प्राणपरायणः शिशुः जघानवादा इददैत्यपुङ्गवं तं गोपपालं गिरिधारिणं भजे। नन्दव्रजं यः स्वकृचेन्दिरालयं चक्रेऽधिकीशां दिवि मोहवृद्धये गोगोपगोपीजनसर्वसौख्यं तं गोपपालं गिरिधारिणं भजे। यं कामदोक्त्री गगनावृतैर्जलैः स्वज्ञातिराज्ये मुदिताभ्यषिञ्चत गोविन्दनामोत्स्वकृत्व्रजौकसां तं गोपपालं गिरिधारिणं भजे। यस्याननाब्जं व्रजसुन्दरी जना दिनक्षये लोचनषट्पदैर्मुदा पिबन्ध्यधीरा विरहादुराभृशं तं गोपपालं गिरिधारिणं भजे। वृन्दावने निर्जरबृन्दवन्दिते काश्चारयन्यः खलु वेणुनिस्वनः गोपाङ्गनाचित्तविमोहमन्मथ तं गोपपालं गिरिधारिणं भजे। यस्वात्मलीला रसधित्सया सदाम् आविश्यकाराग्निकुमारविग्रहं श्रीवल्लभात्वानुसृतैकपालकं तं गोपपालं गिरिधारिणं भजे। गोपेन्द्रसूनोर्गिरिधारिणोऽष्टकं पठेति तं यस्तदनन्यमानसः समुच्यते दुःखमहार्णवाद्भृशं प्राप्नोति दास्यं गिरिधारिणे ध्रुवं। प्रणम्य सम्प्रार्थयते तवाग्रतः त्वदङ्घ्रिरेणुं रघुनाथनामकः श्रीविठ्ठलानुग्रहलब्धसन्मतिः तत्पूरयैतस्य मनोरथार्णवम्। इति श्रीरघुनाथप्रभुकृत श्रीगिरिराजधार्याष्टकं सम्पूर्णम्। 1000 गायों को भोजन कराने जितना महापुण्य देने वाला इस श्री कृष्ण मंत्र को सिर्फ आप ही सुने क्या, इतना काफी है। आपको जो भी लोग जानते हैं सबके साथ इसे शेयर करें, इस वीडियो को लाइक करें। फिर एक वीडियो में मिलते हैं। जय जय शंकर, हर हर शंकर।